हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थं च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायाम् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। विप्रप्रश्नाः अर्थात् विज्ञानप्रदीपकप्रश्नाः द्वितीयः भागः। प्रथमः प्रश्नः, अजातशत्रुः कः? अजातशत्रुः कः? युष्माकं समयः आरब्धः। 20 क्षणात्मकः कालः। 4 विकल्पाः सन्ति। अ धर्मराजः, इ अशोकः, उ अर्जुनः, ऋ बुद्धः। अजातशत्रुः कः? समयः अतीतः अस्ति। उत्तरं पश्यामः। अधर्मराजः अजातशत्रुः धर्मराजः। अग्रिमं प्रश्नं पश्यामः। अत्र वर्तते द्वितीयः प्रश्नः, इन्द्रस्य पुत्रः कः? इन्द्रस्य पुत्रः कः? समयः आरब्धः अस्ति। 4 विकल्पाः सन्ति। अ अनन्तः, इ सुमन्तः, उ जयन्तः, ऋ हेमन्तः। इन्द्रस्य पुत्रः कः? 20 क्षणात्मकः कालः अतीतः अस्ति। साधु उत्तरं पश्यामः। उ जयन्तः इन्द्रस्य पुत्रः भवति, जयन्तः इति। अग्रिमं प्रश्नं पश्यामः। तृतीयः प्रश्नः अत्र वर्तते। सिद्धाः भवन्तु। कैकेय्याः दासी का? अत्र समयः आरब्धः अस्ति। 4 विकल्पाः अपि आगताः। पश्यन्तु। अ इन्दिरा, इ मन्दारा, उ मकरा, ऋ मन्थरा। कैकेय्याः दासी का? 20 क्षणात्मकः कालः। शीघ्रम् उत्तरं लिखन्तु। समयः अभवत्। साधु उत्तरं किम् अस्ति इति पश्यामः। ऋ मन्थरा इति। अस्तु, अग्रिमं प्रश्नं पठामि इदानीं। सिद्धाः भवन्तु। 4थः प्रश्नः अस्ति। वालीसुग्रीवयोः राजधानी का? प्रश्नः आगतः अस्ति। अत्र 4 विकल्पाः अपि आगताः। अ अयोध्या, इ गान्धारा, उ किष्किन्धा, ऋ उज्जयिनी। वालीसुग्रीवयोः राजधानी का? उत्तरं लिखन्तु। सिद्धाः भवन्तु। समयः अभवत्। पश्यामः अत्र किम् उत्तरं साधु अस्ति इति। साधु उत्तरमस्ति उ किष्किन्धा इति। अग्रिमं प्रश्नं
पठामि इदानीं सिद्धाः भवन्तु। पञ्चमः प्रश्नः अत्र आगतः अस्ति। दशरथस्य पुरोहितः कः? समयः आरब्धः अस्ति। चत्वारः विकल्पाः अपि आगताः। अ भरद्वाजः, इ वसिष्ठः, उ विश्वामित्रः, ऋ गौतमः। दशरथस्य पुरोहितः कः? साधु विकल्पं चिन्वन्तु, सिद्धाः भवन्तु। समयः अभवत्। पश्यामः अत्र चतुर्षु विकल्पेषु कः विकल्पः साधु उत्तररूपेण अस्ति इति पश्यामः। इ वसिष्ठः इति साधु उत्तरमस्ति। अस्तु, अग्रिमप्रश्नं पश्यामः। अत्र आगच्छति इदानीं षष्ठः प्रश्नः अस्ति। द्रोणाचार्यस्य पुत्रः कः? समयः आरब्धः, 20 क्षणात्मकः। अत्र चत्वारः विकल्पाः अपि आगताः सन्ति। अ कृपाचार्यः, इ परशुरामः, उ द्रुपदः, ऋ अश्वत्थामा। द्रोणाचार्यस्य पुत्रः कः? शीघ्रं लिखन्तु। समयः अभवत्। पश्यामः किम् उत्तरं साधु अस्ति अत्र इति। ऋ अश्वत्थामा। द्रोणाचार्यस्य पुत्रः आसीत् अश्वत्थामा इति। अग्रिमं सप्तमं प्रश्नं पश्यामः। अत्र आगतः अस्ति प्रश्नः। चतुर्मुखस्य ब्रह्मणः वाहनं किम्? समयः आरप्स्यते इदानीं। चत्वारः विकल्पाः अपि आगताः सन्ति। अ काकः, इ मयूरः, उ शुकः, ऋ हंसः। चतुर्मुखस्य ब्रह्मणः वाहनं किम् इति प्रश्नः। साधूत्तरं चिन्वन्तु, सिद्धाः भवन्तु। समयः अभवत्। पश्यामः अत्र साधु उत्तरं किमस्ति इति। ऋ हंसः इति साधूत्तरं। ब्रह्मणः प्रजापतेः चतुर्मुखस्य वाहनं भवति हंसः। अस्तु, अष्टमं प्रश्नं पश्यामः इदानीं। जनकस्य पुरोहितः कः? समयः आरब्धः अस्ति। चत्वारः विकल्पाः अपि आगताः। अ विश्वामित्रः, इ भरद्वाजः, उ शतानन्दः, ऋ अगस्त्यः। जनकस्य पुरोहितः कः इति प्रश्नः। किमस्ति अत्र साधूत्तरम् इति लिखन्तु। समयः अभवत्। पश्यामः उत्तरं किमस्ति। उ शतानन्दः जनकमहाराजस्य पुरोहितः आसीत्। सः शतानन्दः अहल्या गौतमयोः पुत्रः आसीत्। अस्तु, नवमं प्रश्नं पठामि, सिद्धाः भवन्तु। सुबाहुमारीच राक्षसयोः माता का? प्रश्नः। इदानीं समयः आरब्धः अस्ति। अत्र चत्वारः विकल्पाः सन्ति। अ शूर्पणखा, इ ताटका, उ मण्डोदरी, ऋ हिडिम्बा। सुबाहुमारीच राक्षसयोः माता का इति प्रश्नः। शीघ्रं चिन्तनं कुर्वन्तु। साधु उत्तरं लिखित्वा सिद्धाः भवन्तु। समयस्य ध्वनिः अभवत्। पश्यामः अत्र किम् उत्तरं साधु भवति इति। इ ताटका इति साधु उत्तरं। सुबाहुः मारीचः इति राक्षसद्वयं रामायणे भवति। तत्र तयोः द्वयोः राक्षसयोः माता अस्ति ताटका इति। अस्तु, अग्रिमं दशमं प्रश्नम् अहम् इदानीं दर्शयामि। पठन्तु। अत्र सिद्धाः भवन्तु। मेषादिराशीनां संख्या। दशमः प्रश्नः अस्ति। अत्र समयः आरब्धः। 20 क्षणात्मकः कालः। चत्वारः विकल्पाः अपि आगताः। अ 12, इ 7, उ 9, ऋ 11। मेषादिराशीनां संख्या। भवन्तः जानन्त्येव मेषादिराशयः सन्ति।
समयः अभवत् युष्माकम् इदानीम् उत्तरं पश्यामः। अत्र अस्ति 12 इति साधु उत्तरम्। पश्यन्तु, मेषादिराशीनां संख्या भवति 12। मेष, वृषभ, मिथुन, कटक, सिंह, कन्या, तुला, वृश्चिक, धनु, मकर, कुम्भ, मीन इति सौरमान मासादीनां नामानि सन्ति एतानि। अस्तु, अभिनन्दनानि ये साधु उत्तरं लिखितवन्तः। अग्रे गच्छामि। 11 प्रश्नः अत्र आगतः अस्ति। जयः इति प्रसिद्धः ग्रन्थः कः? युष्माकं समयः आरब्धः अस्ति। 4 विकल्पाः। अ रामायणम्, इ भागवतम्, उ महाभारतम्, ऋ भगवद्गीता। जयः इति प्रसिद्धः ग्रन्थः कः? शीघ्रम् उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अभवत् इति नादः आगतः अस्ति। साधु उत्तरं दर्शयति अत्र। उ महाभारतम्, महाभारतस्य जयः इति अपरं नाम अस्ति। अस्तु, इदानीं भवन्तः साधु उत्तरं लिखितवन्तः इति भावयामि। अग्रिमं 12 प्रश्नं दर्शयामि अत्र। 12 प्रश्नः अस्ति। एषा गुप्तगामिनी नदी, गुप्तगामिनी नदी का इति। अत्र 4 विकल्पाः आगताः। अ जाह्नवी, इ सरस्वती, उ यमुना, ऋ कावेरी। एतासु नदीषु गुप्तगामिनी नदी का? शीघ्रम् उत्तरं चिन्वन्तु। समयः अभवत्। इदानीं पश्यामः साधूत्तरं किमस्ति इति। इ सरस्वती नदी गुप्तगामिनी इति प्रसिद्धा। यत्र त्रिवेणी संगमस्थाने वयं गच्छामः, गंगा यमुनयोः दर्शनं भवति, किन्तु सरस्वती नद्याः दर्शनं न भवति। अतः सा गुप्तगामिनी इति प्रसिद्धा। अभिनन्दनानि ये साधु उत्तरम् अलिखन् तेभ्यः। अस्तु, 13 प्रश्नः इदानीम् आगच्छति। सिद्धाः भवन्तु। अत्र दृश्यते आगतः अस्ति 13 प्रश्नः। भीष्मस्य पिता कः? समयः आरब्धः अस्ति। 4 विकल्पाः आगताः। अ परशुरामः, इ चित्रवीर्यः, उ वेदव्यासः, ऋ शन्तनुः। भीष्मस्य पितुः नाम किम्? सिद्धाः भवन्तु। समयः अभवत् इदानीम्। समयस्य ध्वनिः आगतः अस्ति। अस्तु, साधु उत्तरं किम् अस्ति इति वयं पश्यामः इदानीं। ऋ शन्तनुः भीष्मस्य पिता अस्ति। अस्तु संस्कृतबान्धवाः, अग्रिमप्रश्नं पश्यामः। 14 प्रश्नः आगतः अस्ति। प्रश्नः एवमस्ति। वाल्मीकिरामायणे कति श्लोकाः सन्ति? प्रश्नः। अत्र विकल्पाः आगच्छन्ति। पश्यन्तु। अ 1,00,000 श्लोकाः सन्ति। इ 24,000 श्लोकाः सन्ति। उ 10,000 श्लोकाः सन्ति। ऋ 25,000 श्लोकाः सन्ति। शीघ्रम् उत्तरं लिखन्तु। वाल्मीकिरामायणे कति श्लोकाः सन्ति इति। समयः अभवत्। पश्यामः किमस्ति साधु उत्तरमिति। 24,000 श्लोकाः सन्ति वाल्मीकिरामायणे। महाभारते 1,00,000 श्लोकाः भवन्ति। अस्तु, अभिनन्दनानि ये साधु उत्तरं लिखितवन्तः। अग्रे गच्छामः। 15 प्रश्नः अत्र आगतः अस्ति। किरीटी इति प्रसिद्धः कः? प्रश्नः एवमस्ति। समयः आरब्धः चिन्तनार्थं। 4 विकल्पाः सन्ति। अ भीमः, इ दुर्योधनः, उ अर्जुनः, ऋ बलरामः। किरीटी इति प्रसिद्धः कः? शीघ्रं चिन्तनं कुर्वन्तु, उत्तरं लिखन्तु, सिद्धाः भवन्तु। समयस्य नादः अभवत्। पश्यामः साधु उत्तरं किमस्ति इति। उ अर्जुनः। अर्जुनः किरीटी इति प्रसिद्धः आसीत्। अस्तु, अग्रिमं प्रश्नं पश्यामः इदानीं। 16 प्रश्नः अस्ति। शरवणभवदेवः कः? प्रश्नः एवमस्ति।
अत्र समयः आरब्धः, चत्वारः विकल्पाः अपि आगताः। अ षण्मुखः, इ गणेशः, उ सूर्यः, ऋ अग्निः। एतेषु चतुर्षु विकल्पेषु साधु उत्तरं किं भवति इति भवन्तः चिन्तनं कृत्वा उत्तरं लिखित्वा सिद्धाः भवन्तु। समयः अतीतः अस्ति, केवलं 20 क्षणात्मकः कालः भवति। चिन्तनं शीघ्रं भवेत्। अस्तु, शरवणभवदेवः कः इति प्रश्नस्य उत्तरं साधु उत्तरम् अषण्मुखः इति। षण्मुखः शरवणभवदेवः इति प्रसिद्धः अस्ति। अस्तु, अग्रिमं प्रश्नं वयं पश्यामः इदानीम्। अत्र आगतः अस्ति प्रश्नः, स्वामी विवेकानन्दस्य पूर्वतनं नाम किम्, प्राचीनं नाम किम् आसीत् तस्य इति। अस्तु, अत्र चत्वारः विकल्पाः आगच्छन्। अ धीरेन्द्रः, इ नरेन्द्रः, उ सुरेन्द्रः, ऋ गदाधरः इति। किम् उत्तरं साधु भवति? अत्र स्वामी विवेकानन्दस्य पूर्वतनं नाम किम् आसीत्? चिन्तयित्वा शीघ्रम् उत्तरं लिखित्वा सिद्धा भवन्तु। समयः अतीतः अस्ति, पश्यामः किमस्ति साधु उत्तरम् अत्र। इ नरेन्द्रः, नरेन्द्रः इति तस्य पूर्वतनं नाम आसीत्। अस्तु, अग्रिमः प्रश्नः इदानीम् आगच्छति, सिद्धाः भवन्तु। चिन्तनार्थं प्रश्नः आगतः अस्ति, कृष्णस्य मित्रस्य कुचेलस्य नाम किम् आसीत्? कृष्णस्य मित्रम् आसीत् कुचेलः, तस्य नाम किम् आसीत् इति। पश्यन्तु, अत्र अ माधवः, इ सुदामा, उ बलरामः, ऋ सान्दीपः। किमस्ति अत्र साधु उत्तरं? कृष्णस्य मित्रस्य नाम किम् आसीत्? अस्तु, समयः अतीतः अस्ति, पश्यामः साधु उत्तरं किमस्ति इति। सुदामा कृष्णस्य मित्रम् आसीत्। अभिनन्दनानि ये साधु उत्तराणि लिखितवन्तः। पश्यामः अग्रिमं प्रश्नं, 19 प्रश्नः अत्र प्रदर्शनफलके आगतः अस्ति। पश्यन्तु, दशरथस्य मन्त्री कः? समयः आरब्धः, चत्वारः विकल्पाः अपि अत्र आगताः सन्ति। अ सुभद्रः, इ वसिष्ठः, उ गाधिराजः, ऋ सुमन्त्रः। दशरथस्य मन्त्री कः आसीत्? चिन्तनं कुर्वन्तु शीघ्रम्। समयः अतीतः अस्ति, पश्यामः अत्र समीचीनम् उत्तरं किमस्ति इति। ऋ सुमन्त्रः साधु उत्तरमस्ति इति अत्र दर्शयति। दशरथस्य मन्त्री आसीत् सुमन्त्रः। अस्तु, अन्तिमः प्रश्नः भवति, 20तमः प्रश्नः। सिद्धाः भवन्तु। रावणः सीताम् अपहृत्य कुत्र अस्थापयत्? प्रश्नः एवमस्ति, केवलं 20 क्षणात्मकसमयः आरब्धः, चत्वारः विकल्पाः आगताः। अ पाताले, इ द्वैतवने, उ अशोकवने, ऋ कारागृहे। रावणः सीताम् अपहृत्य कुत्र स्थापितवान् अथवा कुत्र अस्थापयत् इति प्रश्नः। समयः अभवत् चिन्तनार्थम्। इदानीं साधूत्तरं पश्यामः। उ अशोकवने रावणः सीताम् अपहृत्य अशोकवने स्थापितवान्, अशोकवने सः अस्थापयत्। अभिनन्दनानि ये साधूत्तरं लिखितवन्तः। अस्तु, भवताम् अङ्कान् पश्यन्तु, कति साधूत्तराणि भवन्तः लिखितवन्तः इति। कृपया अत्र कमेण्ट् विभागे लिखन्तु। अस्माकं मन्त्रः सदापि भवतु। वदामि संस्कृतं, नमामि भारतम्। धन्यवादः।